श्रीपुरुषोत्तमसहस्रनामस्तोत्रम्। पुराणपुरुषो विष्णुः पुरुषोत्तम उच्यते। नाम्नां सहस्रं वक्ष्यामि तस्य भागवतोद्धृतो। यस्य प्रसादात् वागीशाः प्रजेशा विभवोन्नताः। क्षुद्रा अपि भवन्त्याशु श्रीकृष्णं तं नतोऽस्म्यहम्। अनन्ता एव कृष्णस्य लीलानामप्रवर्तिकाः। उक्ता भागवते गुहा प्रकटा अपि कुत्रचित्। अतस्तानि प्रवक्ष्यामि नामानि मुरवैरिणः। सहस्रं यैस्तु पठितैः पठितं स्यात् सुखामृतो। कृष्णनामसहस्रस्य ऋषिरग्निर्निरूपितः। गायत्री च तथा छन्दो देवता पुरुषोत्तमः। विनियोगः समस्तेषु पुरुषार्थेषु वै मतः। बीजं भक्तप्रियः शक्तिः सत्यवाक् उच्यते हरिः। भक्तोद्धरणयत्नस्तु मन्त्रोऽत्र परमो मतः। अवतारितभक्तांशः कीलकं परिकीर्तितो। अस्त्रं सर्वसमर्थश्च गोविन्दः कवचं मतो। पुरुषोद्यानमत्रोक्तः सिद्धिः शरणसंस्तुतिः। अधिकारलीला श्रीकृष्णः सच्चिदानन्दो नित्यनीला विनोदकृत्। सर्वागमविनोदी च लक्ष्मीशः पुरुषोत्तमः। आदिकालः सर्वकालः कालात्मा मायया वृतगा। भक्तोद्धारप्रयत्नात्मा जगत्कर्ता जगन्मयः। नामलीलापरो विष्णुगो व्यासात्मा सुखमोक्षदः। व्यापि वैकुण्ठदाता च श्रीमद्भागवतागमः। शुकवागमृताद्बिन्दुगो शौनकाद्यखिलेष्टदः। भक्तिप्रवर्तकस्त्राता व्यासचिन्ताविनाशकः। सर्वसिद्धान्तवागात्मा नारदाद्यखिलेष्टदः। अन्तरात्मा ध्यानगम्यो भक्तिरत्नप्रदायकः। मुक्तोपसृप्यः पूर्णात्मा मुक्तानां रतिवर्धनः। भक्तकार्यैकनिरतो द्रौण्यस्रविनिवारकः। भक्तस्मयप्रणेता च भक्तवाक्परिपालकः। ब्रह्मण्यदेवो धर्मात्मा भक्तानां च परीक्षकः। आसन्नगितकर्ता च मायागितकरप्रभुः। उत्तरा प्राणदाता च ब्रह्मास्त्रविनिवारकः। सर्वतः पाणवपतिः परीक्षुक्षुद्धिकारणो। गूगात्मा सर्ववेदेषु भक्तैकहृदयङ्गमः। कुन्तीस्तुत्यप्रसन्नात्मा परमाद्भुतकार्यकृत्। भीष्ममुक्तिप्रदस्वामी भक्तमोघनिवारकः। सर्वावस्थासु संसेव्यः समस्सुखहितप्रदः। कृतकृत्यः सर्वसाक्षी भक्तश्रीरतिवर्धनः। सर्वसौभाग्यनिलयगा परमाश्चर्यरूपधृक्। अनन्यपुरुषस्वामी द्वारका भाग्यभाजनो। बीजसंस्कारकर्ता च परीक्षिज्ञानपोषकः। सर्वत्र पूर्णगुणकः सर्वभूषणभूषितः। सर्वलक्षणदाता च धृतराष्ट्रविमुक्तिदः। सन्मार्गरक्षको नित्यं विदुरप्रीतिपूरकः। लीलाव्योमोगकर्ता च कालधर्मप्रवर्तकः। पाणवानां मोक्षदाता परीक्षित् भाग्यवर्धनः। कलिनिग्रहकर्ता च धर्माधीनां च पोषकः। सत्सङ्गजानकेतुश्च श्रीभागवतकारणो। प्राकृतादृष्टमार्गश्च श्रोतव्यः सकलागमैः। कीर्तितव्यः शुद्धभावैः स्मर्तव्यश्चात्मवित्तमैः। अनेकमार्गकर्ता च नानाविधगतिप्रदः। पुरुषः सकलाधारः सत्त्वैकनिलयात्मभूः सर्वज्ञेयो योगगम्यो भक्त्याग्राह्यस्वरप्रियः जन्मादिसार्थककृतिः लीलाकर्ता पतिः सताम् आदिकर्ता तत्त्वकर्ता सर्वकर्ता विशारदः नानावतारकर्ता च ब्रह्माविर्भावकारणो दशलीलाविनोदी च नानासृष्टिप्रवर्तकः अनेककल्पकर्ता च सर्वदोषविवर्जितः सर्गलीलावैराग्यहेतुगो तीर्थात्मा सर्वतीर्थफलप्रदः तीर्थशुद्धैकनिलयः स्वमार्गपरिपोषकः तीर्थकीर्तिभक्तिगम्यो भक्तानुशयकार्यकृत् भक्ततुल्यः सर्वतुल्यः स्वेच्छा सर्वप्रवर्तकः गुणातीतोऽनवध्यात्मा सर्गलीलाप्रवर्तकः साक्षात् सर्वजगत्कर्ता मगधादिप्रवर्तकः मायाप्रवर्तकः साक्षी मायारतिविवर्धनः आकाशात्मा चतुर्मूर्तिः चतुर्धा भूतभावनः रजप्रवर्तको ब्रह्मा मरीच्यादिपितामहः वेदकर्ता यज्ञकर्ता सर्वकर्ता मिनात्मकः अनेकसृष्टिकर्ता च दशधा सृष्टिकारकः यज्ञाङ्गो यज्ञवारागो भूधरो भूमिपालकः सेतुर्वितरणो जैत्रो हिरण्याक्षान्तकः सुरः दितिकश्यपकामैक हेतुसृष्टिप्रवर्तकः देवाभयप्रदाता च वैकुण्ठाधिपतिर्मगान् सर्वगर्वप्रगारी च सनकाद्यखिलार्थदः सर्वाश्वासनकर्ता च भक्ततुल्यागवप्रदः काललक्षणहेतुश्च सर्वार्थज्ञापकः भक्तोन्नतिकरः सर्वप्रकारः सुखदायकः नानायुद्धप्रकरणो ब्रह्मशापविमोचकः पुष्टिः सर्गप्रणेता च गुणसृष्टिप्रवर्तकः कर्दमेष्टप्रदाता च देवहूत्यखिलार्थदः शुक्लनारायणः सत्यकालधर्मप्रवर्तकः ज्ञानावतारशान्तात्मा कपिलः कालनाशकः त्रिगुणाधिपतिः साङ्ख्यशास्त्रकर्ता विशारदः सर्गदूषण आरी च पुष्टिमोक्षप्रवर्तकः लौकिकानन्ददाता च ब्रह्मानन्दप्रवर्तकः भक्तिः सिद्धान्तवक्ता च सगुणज्ञानदीपकः आत्मप्रदः पूर्णकामो योगात्मा योगभावितः जीवन्मुक्तिप्रदः श्रीमान् अन्यभक्तिप्रवर्तकः कालसामर्थ्यदाता च कालदोषनिवारकः गर्भोत्तमज्ञानदाता कर्ममार्गनियामकः सर्वमार्गनिराकर्ता भक्तिमार्गैकपोषकः सिद्धिहेतुः सर्वहेतुगो सर्वाश्चर्यैककारणो चेदनाचेदनपतिः समुद्रपरिपूजितः साङ्ख्याश्चर्यस्तुतः सिद्धः पूजितः सर्वपूजितः सर्गकर्ता सर्वेशः कोटिसूर्यसमप्रभः अनन्तगुणगम्भीरो मगापुरुषपूजितः अनन्तसुखदाता च ब्रह्मकोटिप्रजापतिः सुधाकोटिस्वास्थ्यकेतुको कामधुक्कोटिकामदः समुद्रकोटिगम्भीरस्तीर्थकोटिसमाह्वयः सुमेरुकोटिनिष्कम्पः कोटिब्रह्माण्डविग्रहः कोट्यश्वमेधपापघ्नो वायुकोटिमगाबलः कोटीन्दुजगदानन्दी शिवकोटिप्रसादकृत् सर्वसद्गुणमागात्म्यः सर्वसद्गुणभाजनो मन्वादिप्रेरको धर्मो यज्ञनारायणः परः आकूतिसोनुर्देवेन्द्रो रुचिजन्माभयप्रदः दक्षिणापतिरोजस्वी क्रियाशक्तिपरायणः दत्तात्रेयो योगपतिः योगमार्गप्रवर्तकः अनसूया गर्भरत्नं ऋषिवंशविवर्धनः। गुणत्रयविभागज्ञश्चतुर्वर्गविशारदः। नारायणो धर्मसूनुगो मूर्तिपुण्ययशस्करः। सहस्रकवचच्छेदी तपस्सारो नरप्रियः। विश्वानन्दप्रदः कर्मसाक्षी भारतपूजितः। अनन्ताद्भुतमागात्म्यो बदरीस्थानभूषणो। जितकामो जितक्रोधो जितसङ्गो जितेन्द्रियः। उर्वशी प्रभवः स्वर्गसुखदायी स्थितिप्रदः। अमानी मानदो गोप्ता भगवच्छास्त्रबोधकः। ब्रह्मादिवन्द्यो अंसश्री मायावैभवकारणो। विविधानन्दसर्गात्मा विश्वपूरणतत्परः। यज्ञजीवनहेतुश्च यज्ञस्वामीष्टबोधकः। नानासिद्धान्तगम्यश्च सप्ततन्तुश्च षड्गुणः। प्रतिसर्गजगत्कर्ता नानालीलाविशारदः। ध्रुवप्रियो ध्रुवस्वामी चिन्तिदादिकदायकः। दुर्लभानन्तफलदो दयानिधिरमित्रगा। अङ्गस्वामी कृपासारो वैन्यो भूमिनियामकः। भूमिदोक्ता प्रजाप्राणपालनैकपरायणः। यशोदादा ज्ञानदाता सर्वधर्मप्रदर्शकः। पुरञ्जनो जगन्मित्रं विसर्गान्तप्रदर्शकः। प्रचेतसां पतिश्चित्रभक्तिजेतुर्जनार्दनः। स्मृतिजेतुर्ब्रह्मभावसायुज्यादिप्रदः शुभः। स्थितिलीलाब्धिरच्युतो विजयप्रदः। स्वस्वामर्त्यप्रदो भक्तकीर्तिहेतुरधोक्षजः। प्रियव्रतप्रियस्वामी स्वेच्छावादविशारदः। संगम्यः स्वप्रकाशः सर्वसङ्गविवर्जितः। इच्छायां च समर्थायास्त्यागमात्रोपलम्भनः। अचिन्त्यकार्यकर्ता च तर्कागोचरकार्यकृत्। शृङ्गाररसमर्यादा आग्निग्रसरजभाजनो। नाभिष्टपूरकः कर्ममर्यादादर्शनोत्सुकः। सर्वरूपोद्भुततमो मायादा पुरुषोत्तमः। सर्वरूपेषु सत्यात्मा कालसाक्षि शशिप्रभः। मेरुदेवी व्रतफल वृषभो भगलक्षणः। जगत्सन्तर्पको मेधरूपी देवेन्द्रदर्पगा। जयन्ती पतिरत्यन्त प्रमाणाशेषलौकिकः। सददान्यस्तभूतात्मा शतानन्दो गुणस्प्रसुगुः। वैष्णवोत्पादनपरः सर्वधर्मोपदेशकः। परहंसक्रिया गोप्ता योगचर्याप्रदर्शकः। चतुर्थाश्रमनिर्णेता सदानन्दशरीरवान्। प्रदर्शितान्यधर्मश्च भरतस्वाम्यपारकृते। यथावत् कर्मकर्ता च सङ्घानिष्टप्रदर्शकः। आवश्यकपुनर्जन्म कर्ममार्गप्रदर्शकः। यज्ञरूपमृगशान्तः सकृष्णः सत्पराक्रमः। रघुगणगतिज्ञश्च रघुगणविमोचकः। भवाटवीतदत्वक्ता मुखयिते रतः। गयस्वामी स्थानवंशकर्ता स्थानविभेदकृते। पुरुषावयवो भूमि विशेषविनिरूपकः। जम्बूद्वीपपतिर्मेरो नाभिपद्मरुगाश्रयः। नानाविभूतिलीलाढ्यो गङ्गोत्पत्तिनिधानकृते। गङ्गामागात्म्यकेतुश्च गङ्गारूपोऽतिगूढकृते। वैकुण्ठदेगगे त्वं भो जन्मकृत् सर्वपावनः। शिवस्वामी शिवोपास्यो गूढः सङ्कर्षणात्मकः। स्थानरक्षार्थमत्स्यादिरूपः सर्वैकपूजितः। उपास्य नानारूपात्मा ज्योतिरूपो गतिप्रदः। सूर्यनारायणो वेदकान्तिरुज्ज्वलवेशदृक्। हंसान्तरिक्षमनः सर्वप्रसवकारणो। आनन्दकर्ता वसुधो बुधो वाक्पतिरुज्ज्वलः। कालात्मा कालकालस्य कालच्छेदनकृत्तुत्तमः। शिशुमारः सर्वमूर्तिरादिदैविकरूपधृक्। अनन्तसुखभोगाढ्यो विवरैश्वर्यभाजनो। सङ्घर्षणो दैत्यपतिः सर्वाधारो बृहद्वपुः। अनन्तनरकच्छेदी स्मृतिमात्रातिनाशनः पोषणः पुष्टिलीला मर्यादाभिन्नशास्त्रकृत् कालान्तकभयच्छेदी नाम सामर्थ्यरूपधृक् उद्धाराणर्गगोप्तात्मा नामादिप्रेरकोत्तमः अजामिलमगादुट्टमोचको गविमोचकः धर्मवक्ता क्लिष्टवक्ता विष्णुधर्मस्वरूपधृक् सन्मार्गप्रेरको धर्ता त्यागहेतुरधोक्षजः वैकुण्ठपुरणेता च दाससमृद्धिकारकः दक्षप्रसादकृद्धंस गुह्यस्तुतिविभावनः स्वाभिप्रायप्रवक्ता च मुक्तजीवप्रसूतिकृत् नारदप्रेरणदात्मा च हर्यस्वब्रह्मभावनः सबला स्वगितो गूढवाक्यार्थज्ञापलक्षणः गूढार्थज्ञापनः सर्वमोक्षान्तप्रतिष्ठितः पुष्टिप्ररोगहेतुस्तथासैकज्ञातकृद्गतः शान्तिकर्ता सुगितकृत् श्रीप्रसुः सर्वकामधुक् पुष्टिवंशप्रणेता च विश्वरूपेट्टदेवता कवचात्मा पालनात्मा वर्मोपचितिकारणो विश्वरूपश्चिरच्छेदी त्वाष्ट्रयज्ञविनाशकः वृत्रस्वामी वृत्रगम्यो वृत्रव्रतपरायणः वृत्रकीर्तिर्वृत्रमोक्षो मघवत्प्राणरक्षकः अश्वमेध अविर्भोक्ता देवेन्द्रामीव भाषकः संसारमोचकश्चित्रकेतुबोधनतत्परः मन्त्रसिद्धिः सुसिद्धिफलदायकः महादेवतिरस्कर्ता भक्त्यै पूर्वार्थनाशकः देवब्राह्मणविद्वैषै वैमुज्ञज्ञापकः शिवः आदित्यो दैत्यराजश्च मगत्पतिरचिन्तकृत् मरुतां वेदकत्राता व्रतात्मा पुंप्रसूतिकृत् ऊतिनीला कर्मात्मा वासनात्मा च ऊतिनीला परायणः समदैत्यः सुरस्वात्मा वैषम्यज्ञानसंश्रयः देहाद्युपाधिरहितः सर्वज्ञः सर्वहेतुविद् ब्रह्मवाक्स्थापनपरः स्वजन्मावधिकार्यकृत् सदसत्वासनाहेतुस्त्रिसत्यो भक्तमोचकः हिरण्यकशुबुद्वेषी प्रविष्टात्मातिभीषणः शान्तिज्ञानादिहेतुश्च प्रह्लादोत्पत्तिकारणो दैत्यसिद्धान्तसद्वक्ता तपःसार उदारधीः दैत्यहेतुप्रकटनो भक्तिचित्रप्रकाशनः सद्वेषहेतु सद्वेषवासनात्मा निरन्तरः नैष्ठुर्यसीमा प्रह्लादवत्सलः सङ्गदोषः मगानुभावसाकारः सर्वाकारप्रमाणभूग स्तम्भप्रसोदिनृगरिगी नृसिंहो भीमविक्रमः विकटास्योललज्जिह्वो नखशस्त्रोजवोत्कटः हिरण्यकशुपुच्छेदी क्रूरदैत्यनिवारकः सिंहासनस्थक्रोधात्मा लक्ष्मीभयविवर्धनः ब्रह्माद्यत्यन्तभयभू अपूर्वाचिन्त्यरूपदृक् भक्तैकशान्तकृतयो भक्तस्तुल्यस्तुतिप्रियः भक्ताङ्गलेखनोद्धूत क्रोधपुज्जन् प्रसन्दधीः स्मृतिमात्रभयत्राता ब्रह्मबुद्धिप्रदायकः गोरूपधार्यमृतपा शिवकीर्तिविवर्धनः। इति श्रीपुरुषोत्तमसहस्रनामस्तोत्रं सम्पूर्णम्।